चोरोऽपि हसितवान्। कस्मिंश्चित् ग्रामे कश्चन वाक्यपटुः वामनः आसीत्। सः वाक्चातुर्येण विनोदेन च जनान् रञ्जयन् ग्रामेषु अटन् धनं सम्पाद्य जीवनं यापयति स्म। जनाः तं वामनभट्टः नाम्ना एव निर्दिशन्ति स्म। कदाचित् सः स्वग्रामतः अन्यग्रामं प्रति गच्छन् आसीत्। आतपाधिक्यं तं बाधते स्म। अतः सः विश्रान्त्यर्थं वृक्षस्य अधः छायायाम् उपविष्टवान्। तं दृष्ट्वा कश्चन तत्समीपम् आगतवान्। सः परशं गृहीतवान् आसीत्। तं दृष्ट्वा एव वामनभट्टः आगतवान् यत् एषः चोरः इति। एतस्मात् कथञ्चित् आत्मा रक्षणीयः इति विचिन्त्य सः पूर्वाभिभाषिताम् अवलम्बमानः उक्तवान्, आहो, भगवान् कीदृशः दयालुः! सूर्यतापं कल्पितवान् सः विश्रान्त्यर्थम् उत्तमां छायाम् अपि कल्पितवान् अस्ति इति। एतत् श्रुत्वा चोरः उक्तवान्, भवान् वामनभट्टनामकः इति अहं जानामि। जनान् हासयन् भवान् प्रभूतं धनं सम्पादयति इत्यपि अहं जानामि। किन्तु एतत् वाग्जालं मत्पुरतः अकिञ्चित्करम्। हासविनोदादीनां द्वेषं करोमि अहम्। अद्यावधि मया न हसितम् एव। मम पिता वदति स्म यत् हासः विपत्तेः कारणम् इति। अतः हासोत्पादनप्रयत्नं परित्यज्य स्वसमीपे विद्यमानं सर्वं धनं विना विरोधम् अर्पयतु इति। एतावत् उक्त्वा सः वामनभट्टस्य धनग्रन्थिं वशीकृतवान्। ततः भवान् बहुजनपरिचयवान् जनः। भवादृशस्य त्यागः मम वृत्तेः हानये स्यात्। अतः भवतः शिरः कर्तयिष्यामि इति सः उक्तवान्। तदा वामनभट्टः हस्तसङ्केतेन तदीयं प्रयत्नं निवारयन्, मित्र, किमेतत् क्रियते भवता? अलं साहसेन। अहं जन्मना एव वामनः। यदि भवान् मम शिरः कर्तयेत् तर्हि मदीयः आकारः पुनरपि ह्रस्वः भवेत्। जनाश्च माम् उपहसेयुः इति उक्तवान्। वामनभट्टस्य साभिनयम् एतत् कथनं श्रुत्वा अप्रयत्नेन एव चोरः हसितवान्। अतः सः जन्मनि मम मुखे हासम् ऐदम्प्राथम्येन भवान् एव आनीतवान्। भवतः सामर्थ्यं दृष्ट्वा सन्तोष्टोऽस्मि। स्वीकरोतु एतत् उपायनत्वेन इति उक्त्वा वामनभट्टीयं धनग्रन्थिं तस्मै एव प्रत्यर्प्य ततः निर्गतवान्।